ನಮಸ್ಕಾರ ಬಂಧುಗಳೇ, ಇಂದು ಪ್ರಥಮ ಫಾಲ್ಗುಣ ಷಷ್ಠಿ. ಈ ಷಷ್ಠಿಯ ದಿನ ತುಂಬಾ ಅಪರೂಪಕ್ಕೆ ಬ್ರಹ್ಮಯೋಗವು ಬಂದಿದೆ. ಹಾಗಾಗಿ ಇಂದು ನಾವು ಶ್ರೀ ಕಾರ್ತಿಕೇಯ ದೇವರ ಒಂದು ಶಕ್ತಿಶಾಲಿ ಮಂತ್ರವನ್ನು ಪಾರಾಯಣ ಮಾಡಿದ್ದೇವೆ. ಶ್ರೀ ಕಾರ್ತಿಕೇಯ ಪಂಚಕ ಅನ್ನುವುದು ಈ ಮಂತ್ರದ ಹೆಸರು ಮತ್ತು ಈ ಮಂತ್ರವನ್ನು ಹಾಲಾಸ್ಯ ಮಹಾತ್ಮೆಯಿಂದ ತೆಗೆದುಕೊಳ್ಳಲಾಗಿದೆ. ಈ ಪಾವನ ದಿನದಂದು ಈ ಮಂತ್ರವನ್ನು ಶ್ರದ್ಧಾಭಕ್ತಿಯಿಂದ ಪ್ರಾತಃ ಕಾಲದಲ್ಲಿ, ಮಧ್ಯಾಹ್ನದ ಸಮಯದಲ್ಲಿ ಮತ್ತು ಸಾಯಂಕಾಲದ ಸಮಯದಲ್ಲಿ ತಲಾ 108 ಬಾರಿ ಪಾರಾಯಣ ಅಥವಾ ಶ್ರವಣ ಮಾಡಿದರೆ ಅತಿ ಶೀಘ್ರದಲ್ಲಿ ಸಕಲ ಇಷ್ಟಾರ್ಥಗಳು ನೆರವೇರುತ್ತವೆ. ಅನೇಕ ಜನ್ಮಗಳಲ್ಲಿ ಮಾಡಿದ ಪಾಪಗಳು ನಾಶವಾಗುತ್ತವೆ. ಮಕ್ಕಳಿಗೆ ಓದಲು ಬರೆಯಲು ಆಸಕ್ತಿ ಹುಟ್ಟುತ್ತದೆ. ನಾಗ ಮತ್ತು ಸರ್ಪದೋಷಗಳಿಂದ ಮುಕ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ಮನಸ್ಸಿಗೆ ಶಾಂತಿ ಲಭಿಸುತ್ತದೆ. ಇಂದಿನ ಮನೆಮದ್ದು ಹೀಗಿದೆ. ಕಿಡ್ನಿ ಸ್ಟೋನ್ ಆಗದಂತೆ ಈ ಮನೆಮದ್ದು ನೋಡಿಕೊಳ್ಳುತ್ತದೆ. ಮನೆಮದ್ದು ಏನೆಂದರೆ, ಒಂದು ಲೋಟ ಎಳನೀರಿಗೆ 1/4 ಚಮಚ ಏಲಕ್ಕಿ ಪುಡಿಯನ್ನು ಹಾಕಿ ಆಗಾಗ ಕುಡಿಯುತ್ತಿರಬೇಕು. ಚಮಚವು ಸಣ್ಣ ಗಾತ್ರದಾಗಿರಬೇಕು. ಈ ರೀತಿ ವಾರಕ್ಕೆ 3 ಅಥವಾ 4 ಬಾರಿ ಮಾಡಿದರೆ ಕಿಡ್ನಿ ಸ್ಟೋನ್ ಆಗದಂತೆ ತಡೆಗಟ್ಟಬಹುದು ಮತ್ತು ಉರಿಮೂತ್ರದ ಸಮಸ್ಯೆಯೂ ಕೂಡ ನಿವಾರಣೆಯಾಗುತ್ತದೆ. ಬಂಧುಗಳೇ, ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನುವ ಆಪ್ಷನನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ನೀವು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿದರೆ ನಮಗೂ ಇನ್ನೂ ಹೆಚ್ಚು ವಿಡಿಯೋ ಮಾಡಲು ಸ್ಫೂರ್ತಿ ಸಿಗುತ್ತದೆ ಮತ್ತು ನಿಮಗೂ ನಮ್ಮ ಹೊಸ ವಿಡಿಯೋ ಅಪ್ಲೋಡ್ ಆದ ತಕ್ಷಣವೇ ಸಿಗುತ್ತದೆ. ಮಂತ್ರಶ್ರವಣ ಮಾಡುವಾಗ ಓಂ ಕಾರ್ತಿಕೇಯಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಬಂಧುಗಳೇ. ಮಂತ್ರಪಾರಾಯಣವನ್ನು ಶುರು ಮಾಡೋಣ. ಪಂಚಕಂ ಕಾರ್ತಿಕೇಯಸ್ಯ ಯಃ ಪಠೇ ಶೃಣುಯಾದಪಿ ಕಾರ್ತಿಕೇಯ ಪ್ರಸಾದತ್ ಸಾ ಸರ್ವಾಭೀಷ್ಟಮವಾಪ್ನುಯಾತ್. ಪಂಚಕಂ ಕಾರ್ತಿಕೇಯಸ್ಯ ಯಃ ಪಠೇ ಶೃಣುಯಾದಪಿ ಕಾರ್ತಿಕೇಯ ಪ್ರಸಾದತ್ ಸಾ ಸರ್ವಾಭೀಷ್ಟಮವಾಪ್ನುಯಾತ್. ಪಂಚಕಂ ಕಾರ್ತಿಕೇಯಸ್ಯ ಯಃ ಪಠೇ ಶೃಣುಯಾದಪಿ ಕಾರ್ತಿಕೇಯ ಪ್ರಸಾದತ್ ಸಾ ಸರ್ವಾಭೀಷ್ಟಮವಾಪ್ನುಯಾತ್. ಪಂಚಕಂ ಕಾರ್ತಿಕೇಯಸ್ಯ ಯಃ ಪಠೇ ಶೃಣುಯಾದಪಿ ಕಾರ್ತಿಕೇಯ ಪ್ರಸಾದತ್ ಸಾ ಸರ್ವಾಭೀಷ್ಟಮವಾಪ್ನುಯಾತ್. ಪಂಚಕಂ ಕಾರ್ತಿಕೇಯಸ್ಯ ಯಃ ಪಠೇ ಶೃಣುಯಾದಪಿ ಕಾರ್ತಿಕೇಯ ಪ್ರಸಾದತ್ ಸಾ ಸರ್ವಾಭೀಷ್ಟಮವಾಪ್ನುಯಾತ್. ಪಂಚಕಂ ಕಾರ್ತಿಕೇಯಸ್ಯ ಯಃ ಪಠೇ ಶೃಣುಯಾದಪಿ ಕಾರ್ತಿಕೇಯ ಪ್ರಸಾದತ್ ಸಾ ಸರ್ವಾಭೀಷ್ಟಮವಾಪ್ನುಯಾತ್. ಪಂಚಕಂ ಕಾರ್ತಿಕೇಯಸ್ಯ ಯಃ ಪಠೇ ಶೃಣುಯಾದಪಿ ಕಾರ್ತಿಕೇಯ ಪ್ರಸಾದತ್ ಸಾ ಸರ್ವಾಭೀಷ್ಟಮವಾಪ್ನುಯಾತ್. ಪಂಚಕಂ ಕಾರ್ತಿಕೇಯಸ್ಯ ಯಃ ಪಠೇ ಶೃಣುಯಾದಪಿ ಕಾರ್ತಿಕೇಯ ಪ್ರಸಾದತ್ ಸಾ ಸರ್ವಾಭೀಷ್ಟಮವಾಪ್ನುಯಾತ್. ಪಂಚಕಂ ಕಾರ್ತಿಕೇಯಸ್ಯ ಯಃ ಪಠೇ ಶೃಣುಯಾದಪಿ ಕಾರ್ತಿಕೇಯ ಪ್ರಸಾದತ್ ಸಾ ಸರ್ವಾಭೀಷ್ಟಮವಾಪ್ನುಯಾತ್. ಪಂಚಕಂ ಕಾರ್ತಿಕೇಯಸ್ಯ ಯಃ ಪಠೇ ಶೃಣುಯಾದಪಿ ಕಾರ್ತಿಕೇಯ ಪ್ರಸಾದತ್ ಸಾ ಸರ್ವಾಭೀಷ್ಟಮವಾಪ್ನುಯಾತ್. ಪಂಚಕಂ ಕಾರ್ತಿಕೇಯಸ್ಯ ಯಃ ಪಠೇ ಶೃಣುಯಾದಪಿ ಕಾರ್ತಿಕೇಯ ಪ್ರಸಾದತ್ ಸಾ ಸರ್ವಾಭೀಷ್ಟಮವಾಪ್ನುಯಾತ್. पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि। कार्तिकेय प्रसादत्सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि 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 कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत् सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत्सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत्सा सर्वाभीष्टमवाप्नुयात्। पञ्चकं कार्तिकेयस्य यः पठे शृणुयादपि कार्तिकेय प्रसादत्सा सर्वाभीष्टमवाप्नुयात्।